ॐ श्री परमात्मने नमः। अथ श्री लक्ष्मीनारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदर सर्वापत्ति निवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासं केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्र गदा पद्म धर श्रीवत्सलाञ्छना मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोत्थापि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षी मामुद्धरार्थं पतितं तवाग्रे। श्रीलक्ष्मीनारायणार्पणमस्तु। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदर सर्वापत्ति निवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासं केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्र गदा पद्म धर श्रीवत्सलाञ्छना मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोत्थापि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षी मामुद्धरार्थं पतितं तवाग्रे। श्रीलक्ष्मीनारायणार्पणमस्तु। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदर सर्वापत्ति निवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासं केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्र गदा पद्म धर श्रीवत्सलाञ्छना मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां। त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोत्थापि पापहर्ता। विज्ञापितं त्वेतदशेषसाक्षी मामुद्धरार्थं पतितं तवाग्रे। श्रीलक्ष्मीनारायणार्पणमस्तु। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्ति निवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासं केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्र गदा पद्म धर श्रीवत्सलाञ्छना मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोत्थापि पापहर्ता। विज्ञापितं त्वेतदशेषसाक्षी मामुद्धरार्थं पतितं तवाग्रे। श्रीलक्ष्मीनारायणार्पणमस्तु। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्ति निवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासं केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्र गदा पद्म धर श्रीवत्सलाञ्छना मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोत्थापि पापहर्ता। विज्ञापितं त्वेतदशेषसाक्षी मामुद्धरार्थं पतितं तवाग्रे। श्रीलक्ष्मीनारायणार्पणमस्तु। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्ति निवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासं केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्र गदा पद्म धर श्रीवत्सलाञ्छना मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः। त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोत्थापि हि पापहर्ता। विज्ञापितं त्वेतदशेषसाक्षी मामुद्धरार्थं पतितं तवाग्रे। श्रीलक्ष्मीनारायणार्पणमस्तु। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदर सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासं केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छना मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोत्थापि हि पापहर्ता। विज्ञापितं त्वेतदशेषसाक्षी मामुद्धरार्थं पतितं तवाग्रे। श्रीलक्ष्मीनारायणार्पणमस्तु। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदर सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासं केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छना मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोत्थापि हि पापहर्ता। विज्ञापितं त्वेतदशेषसाक्षी मामुद्धरार्थं पतितं तवाग्रे। श्रीलक्ष्मीनारायणार्पणमस्तु। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदर सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासं केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छना। मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षी मामुद्धरार्थं पतितं तवाग्रे। श्रीलक्ष्मीनारायणार्पणमस्तु। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्ति निवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासं केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छना मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षी मामुद्धरार्थं पतितं तवाग्रे। श्रीलक्ष्मीनारायणार्पणमस्तु। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्ति निवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासं केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छना मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षी मामुद्धरार्थं पतितं तवाग्रे। श्रीलक्ष्मीनारायणार्पणमस्तु। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्ति निवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासं केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छना मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोत्थापि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षी मामुद्धरार्थं पतितं तवाग्रे। श्रीलक्ष्मीनारायणार्पणमस्तु। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासं केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छना मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोत्थापि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षी मामुद्धरार्थं पतितं तवाग्रे। श्रीलक्ष्मीनारायणार्पणमस्तु। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासं केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छना मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोत्थापि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षी मामुद्धरार्थं पतितं तवाग्रे। श्रीलक्ष्मीनारायणार्पणमस्तु। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण। ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासं केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छना मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोत्थापि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षी मामुद्धरार्थं पतितं तवाग्रे। श्रीलक्ष्मीनारायणार्पणमस्तु। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासं केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छना मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोत्थापि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षी मामुद्धरार्थं पतितं तवाग्रे। श्रीलक्ष्मीनारायणार्पणमस्तु। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासं केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छना मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोत्थापि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षी मामुद्धरार्थं पतितं तवाग्रे। श्रीलक्ष्मीनारायणार्पणमस्तु। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक। नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासं केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छना मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोत्थापि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षी मामुद्धरार्थं पतितं तवाग्रे। श्रीलक्ष्मीनारायणार्पणमस्तु। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासं केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छना मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोत्थापि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षी मामुद्धरार्थं पतितं तवाग्रे। श्रीलक्ष्मीनारायणार्पणमस्तु। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासं केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छना मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोत्थापि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षी मामुद्धरार्थं पतितं तवाग्रे। श्रीलक्ष्मीनारायणार्पणमस्तु। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्ति निवारण ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासं केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्र गदा पद्म धर श्रीवत्सलाञ्छना मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोत्थापि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षी मामुद्धरार्थं पतितं तवाग्रे। श्रीलक्ष्मीनारायणार्पणमस्तु।